ನಮಸ್ಕಾರ, ಶುಭೋದಯ. ನನ್ನೆಲ್ಲ ಆಧ್ಯಾತ್ಮ ಸ್ನೇಹಿತರಿಗೆ ಚಾನಲ್ಗೆ ಸ್ವಾಗತ. ಸ್ನೇಹಿತರೆ, ಇವತ್ತು ಸಪ್ತಮಿ, ಬುಧವಾರ. ವಿಶೇಷವಾಗಿ ಇವತ್ತು ಒಂದು ಶ್ಲೋಕವನ್ನು ಪಾರಾಯಣ ಮಾಡೋಣ. ಈ ಶ್ಲೋಕ ಪಾರಾಯಣದ್ರಿಂದ ಏನು ಪ್ರಯೋಜನ, ಹಾಗಿದ್ರೆ ಏನೆಲ್ಲ ಬದಲಾವಣೆ ನಾವು ಎಕ್ಸ್ಪೆಕ್ಟ್ ಮಾಡ್ಬೋದು ಮೇಡಮ್ ಅನ್ನೋದಾದರೆ, ಸರ್ವ ಕಲ್ಯಾಣದಾತಾರಾಮ್ ಅಂತ ಹೇಳ್ತಾರೆ. ಅಂದರೆ ಯಾವುದೇ ರೀತಿಯ ವ್ಯಾಪಾರ ವ್ಯವಹಾರ, ಯಾವುದೇ ಕೆಲಸಗಳಿರಬಹುದು, ಅಥವಾ ನೀವು ಯಾವುದೋ ಕೆಲಸದಲ್ಲಿರ್ತೀರಿ, ಒಂದೊಳ್ಳೆಯ ಪೊಸಿಷನ್ಗೆ ಹೋಗಬೇಕು ಅಂದ್ಕೊಂಡು ಪ್ರಯತ್ನ ಪಡ್ತಾ ಇರಬಹುದು, ಅಥವಾ ನಿಮ್ಮದೇ ಸ್ವಂತ ಉದ್ಯಮ ಏನಾದರೂ, ವ್ಯಾಪಾರ ಏನಾದರೂ ಇರಬಹುದು, ಅಂಥವರು ಏನರಲ್ಲಾದರೂ ಬದಲಾವಣೆ ನೋಡಬೇಕು, ನಮಗೆ ಈಗಿರೋದು ಸಾಲದು, ಇನ್ನಷ್ಟು ನಮಗೆ ಬದಲಾವಣೆ ಕಾಣಬೇಕು ನಮ್ಮ ಜೀವನದಲ್ಲಿ ಅನ್ನುವಂಥವರು ಈ ಒಂದು ಸ್ತೋತ್ರವನ್ನು ಕೇಳುವಂಥದ್ದು ಅಥವಾ ಹೇಳುವಂಥದ್ದನ್ನು ಮಾಡೋದರಿಂದ ಸಾಕಷ್ಟು ಬದಲಾವಣೆಗಳನ್ನು ನೀವು ನೋಡ್ತೀರಿ. ಆಂಜನೇಯ ಅಂತ ಹೇಳಿದ್ರೆ ಸರ್ವ ಕಾರ್ಯ ಭಗವಂತ ಅಂತ ಹೇಳ್ತೀವಿ. ಅಂದರೆ ನಮ್ಮ ಯಾವುದೇ ರೀತಿ ಕೆಲಸಗಳೇ ಆಗಲಿ, ಕಾರ್ಯಗಳೇ ಆಗಲಿ, ನಾವು ಹನುಮನ ಮುಂದೆ ನಾವು ಆ ಸಂಕಲ್ಪವನ್ನು ಮಾಡಿ ಪ್ರಾರಂಭ ಮಾಡಿದಾಗ ಅದಕ್ಕೆ ಯಾವತ್ತಿಗೂ ಕೂಡ ಸೋಲಾಗೋದಿಲ್ಲ. ಹನುಮ ಎಲ್ಲವನ್ನ ನೋಡ್ಕೊಳ್ತಾನೆ, ಆ ಜವಾಬ್ದಾರಿಯನ್ನು ತಾನು ತೆಗೆದುಕೊಂಡು ನಮಗೆ ಅನುಗ್ರಹವನ್ನು ಮಾಡ್ತಾನೆ. ಏನೇ ಕಷ್ಟ ಸುಖ ಬಂದರೂ ಕೂಡ ಅದನ್ನು ಮೆಟ್ಟಿ ನಿಲ್ಲುವಂಥ ಶಕ್ತಿ ಧೈರ್ಯವನ್ನು ನಮಗೆ ಕೊಡ್ತಾನೆ ಅಂತ ಹೇಳಿ ವೈಶಿಷ್ಟ್ಯ ಹನುಮದೇವರದು. ಆ ರೀತಿಯ ವಿಶೇಷ ಶಕ್ತಿಯುತವಾದಂಥ ಒಂದು ಸ್ತೋತ್ರ ಹನುಮದೇವರ ಒಂದು ಸ್ತೋತ್ರ ಇದು ಅನ್ನುವಂಥದ್ದು. ಬನ್ನಿ, ಈ ಶ್ಲೋಕವನ್ನು ನಾನು 108 ಬಾರಿ ಪಾರಾಯಣವನ್ನು ಮಾಡ್ತೀನಿ. ತುಂಬ ಸರಳವಾದಂಥ ಶ್ಲೋಕ, ನಿಮಗೆ ತುಂಬಾ ಅನುಗ್ರಹ ಮಾಡುವಂಥ ಒಂದು ವಿಶೇಷ ಶ್ಲೋಕ ಇದಾಗಿರುತ್ತೆ. ಪಾರಾಯಣ ಮಾಡಲಿಕ್ಕೆ ಶುರು ಮಾಡೋಣ ಸ್ನೇಹಿತರೆ. ತುಂಬ ಜನ ಸ್ವಲ್ಪ ಪೂರ್ತಿಯಾಗಿ ಕೇಳೇ ಇರೋದಿಲ್ಲ, ಆಗಲೇ ಸ್ಕಿಪ್ ಮಾಡಿಬಿಟ್ಟಿರ್ತೀರಿ. ಪೂರ್ಣವಾಗಿ ಕೇಳಿದಾಗ ನಿಮಗೂ ಕೂಡ ಒಂದು ವಿಶೇಷ ಮಾಹಿತಿಗಳು ನಿಮಗೆ ಸಿಗತ್ತೆ. ಜೊತೆಗೆ ಆ ಶ್ಲೋಕವನ್ನು ಕೇಳಿ ಅದರ ಒಂದು ಅನುಭವವನ್ನು, ಅನುಗ್ರಹವನ್ನು ಪಡ್ಕೊಳ್ಳಿ ಅಂತ ಹೇಳೋಕ್ಕೆ ನಾನು ಇಷ್ಟಪಡ್ತೀನಿ. ಬನ್ನಿ, ಶ್ಲೋಕ ಪಾರಾಯಣ ಶುರು ಮಾಡೋಣ. ಸರ್ವಕಲ್ಯಾಣದಾತಾರಂ ಸರ್ವ ಆಪತ್ನಿವಾರಕಂ ಅಪಾರ ಕರುಣಾಮೂರ್ತಿಂ ಆಂಜನೇಯಂ ನಮಾಮ್ಯಹಂ. ಅಂಜನಾಗರ್ಭಸಂಭೂತಂ ಕುಮಾರಂ ಬ್ರಹ್ಮಚಾರಿಣಂ ದುಷ್ಟಗ್ರಹವಿನಾಶಂ ತಂ ಹನುಮಂತಂ ಉಪಾಸ್ಮಹೇ. ರಾಮಧೂತ ಮಹಾಧೀರ ರುದ್ರವೀರ್ಯಸಮುದ್ಭವ ಅಂಜನಾಗರ್ಭಸಂಭೂತ ವಾಯುಪುತ್ರ ನಮೋಸ್ತುತೇ. ಬುದ್ಧಿರ್ಬಲಂ ಯಶೋಧೈರ್ಯಂ ನಿರ್ಭಯತ್ವಂ ಅರೋಗತಾ ಅಜಾಡ್ಯಂ ವಾಕ್ಪಟುತ್ವಂ ಚ ಹನುಮಾತ್ ಸ್ಮರಣಾತ್ ಭವೇತ್. ಅಂಜನಾನಂದನಂ ವೀರಂ ಜಾನಕೀಶೋಕನಾಶನಂ ಕಪೀಶಮಕ್ಷಹಂತಾರಂ ವಂದೇ ಲಂಕಾಭಯಂಕರಂ. ಮನೋಜವಂ ಮಾರುತತುಲ್ಯವೇಗಂ ಜಿತೇಂದ್ರಿಯಂ ಬುದ್ಧಿಮತಾಂ ವರಿಷ್ಠಂ ವಾತಾತ್ಮಜಂ ವಾನರಯೂಥಮುಖ್ಯಂ ಶ್ರೀರಾಮದೂತಂ ಶರಣಂ ಪ್ರಪದ್ಯೆ. ಉಲ್ಲಂಘ್ಯ ಸಿಂಧೋ ಸಲಿಲಂ ಸಲೀಲಂ ಯಃ ಶೋಕವಹ್ನಿಂ ಜನಕಾತ್ಮಜಾಯಾಃ ಆದಾಯ ತೇನೈವ ದದಾಹ ಲಂಕಾಂ ನಮಾಮಿ तं ಪ್ರಾಂಜಲಿರಾಂಜನೇಯಂ. ಆಂಜನೇಯಮತಿಪಾಟಲಾನನಂ ಕಾಂಚನಾದ್ರಿಕಮನೀಯವಿಗ್ರಹಂ ಪಾರಿಜಾತತರುಮೂಲವಾಸಿನಂ ಭಾವಯಾಮಿ ಪವಮಾನನಂದನಂ. ಯತ್ರ ಯತ್ರ ರಘುನಾಥಕೀರ್ತನಂ ತತ್ರ ತತ್ರ ಕೃತಮಸ್ತಕಾಂಜಲಿಂ ಬಾಷ್ಪವಾರಿ ಪರಿಪೂರ್ಣಲೋಚನಂ ಮಾರುತಿಂ ನಮತ ರಾಕ್ಷಸಾಂತಕಂ. ಸರ್ವಕಲ್ಯಾಣದಾತಾರಂ ಸರ್ವ ಆಪತ್ನಿವಾರಕಂ ಅಪಾರ ಕರುಣಾಮೂರ್ತಿಂ ಆಂಜನೇಯಂ ನಮಾಮ್ಯಹಂ. ಅಂಜನಾಗರ್ಭಸಂಭೂತಂ ಕುಮಾರಂ ಬ್ರಹ್ಮಚಾರಿಣಂ. दुष्टग्रहविनाशं तं हनुमन्तम् उपास्महे। रामधूत महाधीर रुद्रवीर्यसमुद्भव अञ्जना गर्भसम्भूत वायुपुत्र नमोऽस्तु ते। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमात् स्मरणात् भवेत्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। उल्लङ्घ्य सिन्धो सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। सर्वकल्याणदातारं सर्व आपत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। अञ्जनागर्भसम्भूतं कुमारं ब्रह्मचारिणं दुष्टग्रहविनाशं तं हनुमन्तम् उपास्महे। रामधूत महाधीर रुद्रवीर्यसमुद्भव अञ्जना गर्भसम्भूत वायुपुत्र नमोऽस्तु ते। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमात् स्मरणात् भवेत्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। उल्लङ्घ्य सिन्धो सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। सर्वकल्याणदातारं सर्व आपत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। अञ्जनागर्भसम्भूतं कुमारं ब्रह्मचारिणं दुष्टग्रहविनाशं तं हनुमन्तम् उपास्महे। रामधूत महाधीर रुद्रवीर्यसमुद्भवा अञ्जना गर्भसम्भूता वायुपुत्रा नमोऽस्तु ते। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमात् स्मरणात् भवेत्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। उल्लङ्घ्य सिन्धो सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। सर्वकल्याणदातारं सर्व आपत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। अञ्जनागर्भसम्भूतं कुमारं ब्रह्मचारिणं दुष्टग्रहविनाशं तं हनुमन्तम् उपास्महे। रामधूत महाधीर रुद्रवीर्यसमुद्भवा अञ्जना गर्भसम्भूत वायुपुत्रा नमोऽस्तु ते। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमात् स्मरणात् भवेत्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। उल्लङ्घ्य सिन्धो सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। सर्वकल्याणदातारं सर्व आपत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। अञ्जनागर्भसम्भूतं कुमारं ब्रह्मचारिणं दुष्टग्रहविनाशं तं हनुमन्तम् उपास्महे। रामधूत महाधीर रुद्रवीर्यसमुद्भवा अञ्जना गर्भसम्भूत वायुपुत्र नमोऽस्तु ते। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमात् स्मरणात् भवेत्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। उल्लङ्घ्य सिन्धो सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। सर्वकल्याणदातारं सर्व आपत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। अञ्जनागर्भसम्भूतं कुमारं ब्रह्मचारिणं दुष्टग्रहविनाशं तं हनुमन्तम् उपास्महे। रामधूतमहाधीर रुद्रवीर्यसमुद्भव अञ्जनागर्भसम्भूत वायुपुत्र नमोऽस्तु ते। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमात् स्मरणात् भवेत्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। उल्लङ्घ्य सिन्धो सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। सर्वकल्याणदातारं सर्व आपत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। अञ्जनागर्भसम्भूतं कुमारं ब्रह्मचारिणं दुष्टग्रहविनाशं तं हनुमन्तम् उपास्महे। रामधूतमहाधीर रुद्रवीर्यसमुद्भव अञ्जनागर्भसम्भूत वायुपुत्र नमोऽस्तु ते। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता। अजाड्यं वाक्पटुत्वं च हनुमात् स्मरणात् भवेत्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। उल्लङ्घ्य सिन्धो सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। सर्वकल्याणदातारं सर्व आपत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। अञ्जनागर्भसम्भूतं कुमारं ब्रह्मचारिणं दुष्टग्रहविनाशं तं हनुमन्तम् उपास्महे। रामधूतमहाधीर रुद्रवीर्यसमुद्भव अञ्जनागर्भसम्भूत वायुपुत्र नमोऽस्तु ते। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमात् स्मरणात् भवेत्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। उल्लङ्घ्य सिन्धो सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। सर्वकल्याणदातारं सर्व आपत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। अञ्जनागर्भसम्भूतं कुमारं ब्रह्मचारिणं दुष्टग्रहविनाशं तं हनुमन्तम् उपास्महे। रामधूतमहाधीर रुद्रवीर्यसमुद्भव अञ्जनागर्भसम्भूत वायुपुत्र नमोऽस्तु ते। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमात् स्मरणात् भवेत्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। उल्लङ्घ्य सिन्धो सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। सर्वकल्याणदातारं सर्व आपत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। अञ्जनागर्भसम्भूतं कुमारं ब्रह्मचारिणं दुष्टग्रहविनाशं तं हनुमन्तम् उपास्महे। रामधूतमहाधीर रुद्रवीर्यसमुद्भव अञ्जनागर्भसम्भूत वायुपुत्र नमोऽस्तु ते। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमात् स्मरणात् भवेत्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। उल्लङ्घ्य सिन्धो सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। सर्वकल्याणदातारं सर्व आपत्निवारकम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। अञ्जनागर्भसम्भूतं कुमारं ब्रह्मचारिणं दुष्टग्रहविनाशं तं हनुमन्तम् उपास्महे। रामधूतमहाधीर रुद्रवीर्यसमुद्भव अञ्जनागर्भसम्भूत वायुपुत्र नमोऽस्तु ते। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमात् स्मरणात् भवेत्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। उल्लङ्घ्य सिन्धो सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्।